ॐ नमो भगवते वासुदेवाय। ॐ नमो नारायणाय। Narayaneeyam, Dashakam 7, Shloka 3. कः असौ कः असौ कः असौ कोऽसौ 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 माम् अवदत् माम् अवदत् माम् अवदत् माम् अवदत् माम् अवदत् माम् अवदत् पुमान् इति पुमान् इति पुमान् इति कोऽसौ मामवदत् पुमान् इति कोऽसौ मामवदत् पुमान् इति कोऽसौ मामवदत् पुमान् इति जल आपूर्णे जल आपूर्णे जल आपूर्णे जलापूर्णे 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 जगन्मण्डले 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 जलापूर्णे जगन्मण्डले जलापूर्णे जगन्मण्डले जलापूर्णे जगन्मण्डले कोऽसौ मामवदत् पुमानिति कोऽसौ मामवदत् पुमानिति कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले जलापूर्णे जगन्मण्डले जलापूर्णे जगन्मण्डले कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु उद्वीक्ष्य दिक्षु उद्वीक्ष्य दिक्षु उद्वीक्ष्य दिक्षुद्वीक्ष्य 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 किम् अपि अनीक्षितवता किम् अपि अनीक्षितवता किम् अपि अनीक्षितवता किमप्यनीक्षितवता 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 वाक्य अर्थम् उत्पश्यता वाक्य अर्थम् उत्पश्यता वाक्य अर्थम् उत्पश्यता वाक्यार्थमुत्पश्यता वाक्यार्थमुत्पश्यता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता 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 दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता दिव्यं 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 वर्षसहस्रं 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 दिव्यं वर्षसहस्रं दिव्यं वर्षसहस्रं दिव्यं वर्षसहस्रम् आक्ततपसा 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 दिव्यं वर्षसहस्रमाक्ततपसा दिव्यं वर्षसहस्रमाक्ततपसा दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वं तेन त्वं तेन त्वं आराधितः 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 तेन त्वमाराधितः तेन त्वमाराधितः तेन त्वमाराधितः दिव्यं वर्षसहस्रसमाक्ततपसा दिव्यं वर्षसहस्रसमाक्ततपसा दिव्यं वर्षसहस्रसमाक्ततपसा तेन त्वमाराधित तेन त्वमाराधितः तेन त्वमाराधितः दिव्यं वर्षसहस्रसमाक्ततपसा तेन त्वमाराधितः दिव्यं वर्षसहस्रसमाक्ततपसा तेन त्वमाराधितः दिव्यं वर्षसहस्रसमाक्ततपसा तेन त्वमाराधितः। तस्मै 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 दर्शितवान् असि दर्शितवान् असि दर्शितवान् असि दर्शितवानसि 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 स्वनिलयं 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 वैकुण्ठम् एक अद्भुतं वैकुण्ठम् एक अद्भुतं वैकुण्ठम् एक अद्भुतं वैकुण्ठमेकाद्भुतं वैकुण्ठमेकाद्भुतं वैकुण्ठमेकाद्भुतम्। तस्मै दर्शितवानसि स्वनिलयं तस्मै दर्शितवानसि स्वनिलयं तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतं वैकुण्ठमेकाद्भुतं वैकुण्ठमेकाद्भुतम्। तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम् तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णी जगन्मण्डली दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्। कोऽसौ मामवदत् पुमानिति जलापूर्णे जगन्मण्डले दिक्षु द्वीक्ष्य किमप्यनीक्षितवता वाक्यार्थमुत्पश्यता। दिव्यं वर्षसहस्रमाक्ततपसा तेन त्वमाराधितः तस्मै दर्शितवानसि स्वनिलयं वैकुण्ठमेकाद्भुतम्।